हरिः ॐ चन्द्रमा मनसो मनसश्चन्द्रमाश्चन्द्रमा मनसः मनसो जातो जातो मनसो मनसो जाता जातश्चक्षोश्चक्षोर्जातो जातश्चक्षोः चक्षोः सूर्यः सूर्यश्चक्षोश्चक्षोः सूर्यः सूर्यो अजायता जायत सूर्यः सूर्यो अजायत अजायतेत्यजायत श्रोत्राद्वायुर्वायुः श्रोत्राक्श्रोत्राद्वायुः वायुश्च च वायुर्वायुश्च च प्राणः प्राणश्च च प्राणः प्राणश्च च प्राणः प्राणश्च च मुखान्मुखाच्च च च मुखात् मुखादग्निरग्निर्मुखान्मुखादग्निः अग्निरजायताजायताग्निरग्निरजायत अजायतेत्यजायत नाभ्या आसीदासीन्नाभ्यानाभ्या आसीत आसीदन्तरिक्षमन्तरिक्षमासीदासीदन्तरिक्षम् अन्तरिक्षगं शीर्ष्णः शीर्ष्णोर्तरिक्षमन्तरिक्षगं शीर्ष्णः शीर्ष्णोर्द्यौर्द्यौः शीर्ष्णः शीर्ष्णोद्यौः द्यौः सगं सन्द्यौर्द्यौः समवर्तत वर्तत सगं समवर्तत अवर्ततेत्य वर्तत पद्भ्यां भूमिर्भूमिः पद्भ्यां पद्भ्यां भूमिः पद्भ्यामिति पद्भ्यां भूमिद्दिशो द्विशो भूमिर्भूमि भूमिद्दिशो दिशो भूमिर्भूमिर्दिशः दिशः श्रोत्राक्श्रोत्राद्दिशो दिशः श्रोत्रात् श्रोत्रात्तथा तथा श्रोत्राक्श्रोत्रात्तथा तथा लोकान् लोकास्तथा तथा लोकान् लोकान् अकल्पयन् अकल्पयन् लोकान् लोकान् अकल्पयन् अकल्पयन् नित्यकल्पयन् जत्पौरुखेण पौरुखेण जद्यत्पौरुखेण पौरुखेण हविका हविका पौरुखेण पौरुखेण हविका हविका देवा देवा हविका
हविखा देवाः देवा यज्ञं यज्ञं देवा देवा यज्ञम् यज्ञमतन् वत यज्ञं यज्ञमतन् वत आतन् वतेत्यतन् वत बसन्तोस्यास्य बसन्तो बसन्तोस्य अस्यासीदासीदस्यास्यासीत आसीदाज्यमाज्यमासीदासीदाज्यम् आज्यं ग्रीक्मो ग्रीक्म आज्य माज्यं ग्रीक्मः ग्रीक्म इद्म इद्मो ग्रीक्मो ग्रीक्म इद्मः इद्मः सरक्ष रदि इद्मा इद्माः सरत सरद्धविर्हविः सरक्षरद्धविः हविरिति हविः सप्तास्यास्य सप्त सप्तास्य अस्यासन्नासन्नस्यास्यासन् आसन् परिधायः परिधाय आसन्नासन् परिधायः परिधायस्त्री परिधायस्त्रिस्त्रीः परिधायः परिधायस्त्रीः परिधाय इति परिधायाः त्रिः सप्त सप्त त्रिस्त्रिः सप्त सप्त समिधाः समिधाः सप्त सप्त समिधाः समिधाः क्रेताः क्रेताः समिधाः समिधाः क्रेताः समिध इति सम इधः क्रेता इति क्रेताः देवा यद्यद्य देवा देवा जत यद्यज्ञं यज्ञं यद्यद्यज्ञम् यज्ञन्तन्वानास्तन्वाना यज्ञं यज्ञन्तन्वानाः तन्वाना अवध्नन् बध्नन्स्तन्वानास्तन्वाना अवध्नन् अवध्नन् पौरुखं पौरुखम् अवध्नन् नवध्नन् पौरुखम् पौरुखम् पशुं पशुं पौरुखम् पौरुखम् पशुं पशुमिति पशुं यज्ञेन यज्ञं यज्ञं यज्ञे न यज्ञेन यज्ञं यज्ञमयजन्त यजन्त यज्ञं यज्ञमयजन्त अयजन्त देवा देवा अयजन्तायजन्त देवाः देवास्तानितानि देवा देवास्तानि
तानि धर्माणि धर्माणि तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमानि प्रथमान्यासन्नासन् प्रथमानि प्रथमान्यासन् आसन् नित्यासन् तेह हते तेह हनाकन्नाकगुं हः नाकम्म नाकं महिमानो महिमानो नाकन्नाकं महिमानः महिमानः सचन्त सचन्त महिमानो महिमानः सचन्त सचन्त जतरा जतरा सचन्त सचन्त जतरा जतरा पूर्वे पूर्वे जतरा जतरा पूर्वे पूर्वे साध्याः साध्याः पूर्वे पूर्वे साध्याः साध्याः सन्ति सन्ति साध्याः साध्याः सन्ति सन्ति देवा देवाः सन्ति सन्ति देवाः देवा इति देवाः अभ्याः संभृताः संभृतोभ्योऽभ्याः संभृताः अद्य इत्यात इत्यात भ्याः संभृताः पृथिव्यै पृथिव्यै संभृताः संभृताः पृथिव्यै संभृत इति संभृताः पृथिव्यैरसाद्रसात् पृथिव्यै पृथिव्यै रसात् रसाच्च च रसाद्रसाच्च च विश्वकर्माणो विश्वकर्मणश्च च विश्वकर्मणः विश्वकर्मणः सगुं शं विश्वकर्माणो विश्वकर्मणः शं विश्वकर्मण इति विश्वकर्मणः समवर्तत वर्तत सगुं समवर्तत अवर्तताग्रेग्रे वर्तता वर्तताग्रे अग्र इत्यग्रे तस्य तुष्टा तुष्टा तस्य तस्य तुष्टा तुष्टा वेद धद्वेद धत्त्वष्टा त्वष्टा वेद धत् वेद धत् रूपगुं रूपं वेद ध वेद धत् दधद्रूपम् बिदधदिति बिदधत रूपमेति रूपगुं रूपमेति एति तत्तदेति
चित्तेति तत् तन्मर्त्यसिया मर्त्यसिया तत् तन्मर्त्यसिया मर्त्यसिया देवत्वं देवत्वं मर्त्यसिया मर्त्यसिया देवत्वं देवत्वमा जानमा जानन् देवत्वं देवत्वमा जानम् देवत्वमेति देवत्वं मा आजानमगरे ग्र आजानमाजानमगरे आजानमित्याजानम् अग्र इत्यग्रे वेदाहमहं वेद वेदाहम् अहमेतमेत महमहमेतम् एतं पुरुखं पुरुखमेतमेतं पुरुखं पुरुखं महान्तं महान्तं पुरुखं पुरुखं महान्तं महान्तमादित्यवर्णमादित्यवर्णम् महान्तं महान्तमादित्यवर्णम् आदित्यवर्णन्तमसस्तमस आदित्यवर्णमादित्यवर्णन्तमसः आदित्यवर्णमित्यादित्या वर्णम् तमसः परस्तात् परस्तात् तमसः तमसः परस्तात् परस्तादिति परस्तात् तमेवैव तन्तमेव एव वेदित्वा वेदित्वै वै वेदित्वा वेदित्वात्याते वेदित्वा वेदित्वा ते आते मृत्युं मृत्युमत्याते मृत्युं मा मृत्युं मेते ते मृत्यु मृत्यु मेति एतेन नैतेतेन एतेन नैतेतेन नान्योन्यो न नान्यः अन्यः पन्थाः पन्था अन्योन्यः पन्थाः पन्था विद्यते विद्यते पन्थाः पन्था विद्यते विद्यते यनायायना य विद्यते विद्यते यनाय अयनायेत्ययनाय प्रजापतिश्च रतिचरति प्रजापतिः प्रजापतिश्च रति प्रजापतिरिति प्रजापतिः चरति गर्भे गर्भे चरति चरति गर्भे गर्भे अन्तरन्तर्गर्भे गर्भे अन्तः अन्तर्जायमानो जायमानोऽन्तरन्तर्जा
यमानः अजायमानो बहुधा बहुधा जायमानो जायमानो बहुधा बहुधा बिबि बहुधा बिबि बहुधा बहुधा बि बिजायते जायते बिबिजायते जायत इति जायते तसिया जोनिं जोनिं तसिया तसिया जोनिं परि परि योनिं जोनिं परि परि पश्यन्ति पश्यन्ति परि परि पश्यन्ति पश्यन्ति धीरा धीराः पश्यन्ति पश्यन्ति धीराः धीरास्तस्मिन् तस्मिन् धीरा धीरास्तस्मिन् तस्मिन् हः तस्मिन् तस्मिन् ह हतस्थुस्तस्थुर्हः तस्थुः तस्थुर्भुवनानि भुवनानि तस्थुस्तस्थुर्भुवनानि भुवनानि विश्वा विश्वा भुवनानि भुवनानि विश्वा विश्वेति विश्वा जो देवेभ्यो देवेभ्यो जो जो देवेभ्यः देवेभ्य आतपतियातपाते देवेभ्यो देवेभ्य आतपति आतपति जो ज आतपतियातपाति जा आतपतित्यातपाति जो देवानां देवानां जो जो देवानां मा देवानां पुरोहिताः पुरोहितो देवानां देवानां पुरोहिताः पुरोहित इति पुराः हिताः पूर्वो जो जह पूर्वः पूर्वो जह जो देवेभ्यो देवेभ्यो जो जो देवेभ्यः देवेभ्यो जातो जातो देवेभ्यो देवेभ्यो जातः जातो नमो नमो जातो जातो नमः नमो रुचाय रुचाय नमो नमो रुचाय रुचाय ब्राह्माये ब्राह्माये रुचाय रुचाय ब्राह्माये ब्राह्माय इति ब्राह्माये रोचं ब्राह्मन् ब्राह्मगं रोचगं रोचं ब्राह्मं ब्राह्मं जनयन् तो जनयन्तो ब्राह्मन्
ब्राह्मण जनयन्तः जनयन्तो देवा देवा जनयन्तो जनयन्तो देवा देवा अग्रे ग्रे देवा देवा अग्रे अग्रे तत्तदग्रे ग्रे तत् तदब्रुवन् अब्रुवंस्तत्तदब्रुवन् अब्रुवन् नित्यब्रुवन् जस्त्वा त्वा जो जस्त्वा त्वयि वमेवं त्वा त्वयि वम् एवं ब्राह्मणो ब्राह्मण एवमेवं ब्राह्मणः ब्राह्मणो विद्याद् विद्याद् ब्राह्मणो ब्राह्मणो विद्यात् विद्यात्तस्य तस्य विद्याद् विद्यात्तस्य तस्य देवा देवास्तस्य तस्य देवाः देवा आसन् आसन् देवा देवा आसन् आसन् पशे पशे सन् आसन् पशे बास इति बासे श्रीश्च च श्रीः श्रीश्च च ते ते च च ते ते लक्ष्मीर्लक्ष्मीस्ते ते लक्ष्मी लक्ष्मीश्च च लक्ष्मीर्लक्ष्मीश्च च पत् पत्न्यौ पत्न्यौ च च पत्न्यौ पत्न्या बहोरात्रे अहोरात्रे पत्न्यौ पत्न्या बहोरात्रे अहोरात्रे पार्श्वे पार्श्वे अहोरात्रे अहो रात्रे पार्श्वे अहो रात्रे इत्याहो रात्रे पार्श्वे नक्षत्राणि नक्षत्राणि पार्श्वे पार्श्वे नक्षत्राणि पार्श्वे इति पार्श्वे नक्षत्र ूपगुंगूपन् नक्षत्राणि नक्षत्राणि रूपम् रूपमस्विना वस्विनौ रूपगुं रूपमस्विनौ अस्विनौ व्यात्तं व्यात्तम् अश्विनौ व्यात्तं व्यात्तमश्विन वश्विनौ व्यात्तं व्यात्तमिति वि आत्तं इष्णन्नि खाडे खाडे श्णन्नि खा इखडन इसडन निखाडे खाडे लन निसडन निखाला इखाला मुमा मुमी खाडे खाला मुमा अमुम्मे मे मुमा मुम्मे मा इखाडे खाला मे मा इखाला
ईखाळ सर्वलोकगुं सर्वलोकमीखाळे खाळ सर्वलोकम् सर्वलोकम् मे मे सर्वलोकगुं सर्वलोकम् मे सर्वलोकमिति सर्वलोकम् म ईखाळे खाळ मे म ईखाळ ईखाळे तीखाळ हरिः ओम। इति माध्यन्दिनीय पौरुषाध्यायस्य एकत्रिंशोऽध्यायस्य जटापाठः सम्पूर्णः। हरि ओम तत्सत। वीडियो को लाइक शेयर सब्सक्राइब करें और ये पुरुषाध्याय के जटापाठ का भाग नंबर 2 है। एक नंबर भाग का पहले वीडियो बनाया जा चुका है और अधिक से अधिक वीडियो को शेयर करें अपने मित्रों को अपने इष्टजनों को। ओम विष्णवे नमः।